ब्रह्मेश वन्द्यहरौ श्रुतिगेयकीर्तौ बाहुद्वये प्रविलसद्वरचक्रशङ्खे अन्तर्गतो वसति कुञ्जरवक्त्रदेवः योगीन्द्रसिंह जगतः कुरु सुप्रभातम्। निर्वैरभावमधिगत्य गजः स सिंहः यत्रास्ति तत्र विबुधाधिपगच्छ शीघ्रम् स्वप्नेऽन्यवेदि गणपेन स भट्टयित्थम् लक्ष्मीन्द्रसिंह जगतः कुरु सुप्रभातम्। प्राचीमुखो गजमुखं खलु पश्चिमस्थम् सिंहो विलोकयति गूढतयात्र देवः एवं हि मन्त्रिमुखतः श्रुतवान् स भट्टः कूटस्थकूटजगतः कुरु सुप्रभातम्। आश्चर्यमेतदभिवीक्षितु कामयेशः राज्ञा सहैव निरगात् प्रथितः प्रभावः क्षेत्रं च कूटमतिसुन्दरमापसद्यः श्रीनारसिंह जगतः कुरु सुप्रभातम्। राज्ञो गुरुर्नरहरेरवलोकनार्थम् स्वप्नस्य तत्त्वमवगन्तुमनन्यचित्तः दध्यौ सपूर्णकलशार्घ्यसमेतपाणिः योगीन्द्रसिंह जगतः कुरु सुप्रभातम्। ब्रह्मे च विष्णुवपुषे महसे परस्मै सिंहेन्द्रनागवदनाय नमो नमस्ते कण्ठादधो मनुजनिग्रह देवदेव लक्ष्मीन्द्रसिंह जगतः कुरु सुप्रभातम्। एवं स्तुतिं सपदि कुर्वति भट्टवर्ये कूटस्थलोकभयकारी भयापहारी स्पष्टं वचो गगनतो निरगात्तदानीं श्रीनारसिंह जगतः कुरु सुप्रभातम्। सदा वसति कुञ्जरवक्त्रदेवः पश्यन्मुखं नरहरेर्नरैः प्रशान्तम् श्रुत्वेति चातिमुदितः प्रणुतिं चकार कूटस्थकूटजगतः कुरु सुप्रभातम्। एवं स्तुते गजमुखः सहसा विरासीत् बिभ्रद्दशायुधवरान् प्रियया समेतः कण्ठादधः प्रविलसन्नरदेह एषः योगीन्द्रसिंह जगतः कुरु सुप्रभातम्।
स्वप्ने मया गजमुखः खलु दृष्ट एषः स्मृत्वेति पूजयति देवमिमं सहर्षम् तं प्रार्थयत्यनुदिनं वसचात्र देव लक्ष्मी नृसिंह जगत कुरु सुप्रभातम्। भक्तार्थनां कलयितुं निजगाद विघ्नो विघ्नाद्रिभेदनवरं गणयागमत्र वासिष्ठतन्त्रविहितं कुरु सद्य इत्थं श्रीनारसिंह जगत कुरु सुप्रभातम्। राजा परं निजगुरुं निजगादतूर्णम् भट्टार्यया जय गुरो गणयागमत्र मायाञ्जयामि च भजामि यशोधनादि कूटस्थकूटजगत कुरु सुप्रभातम्। भट्टोऽपि राजवचनात् परिहृष्टचेताः तय्याजयत्यनुदिनं गणपो मखेतु स्वीकृत्य भागमथ विघ्नहरो बभूव योगीन्द्रसिंह जगत कुरु सुप्रभातम्। देवस्य जातु नयनाग्निघतां स्वभूमिं कश्चिद्विजः समभिवीक्ष्य जघान देवम् तत्प्रीतये परमुखो हि बभूव देवः लक्ष्मी नृसिंह जगत कुरु सुप्रभातम्। तीक्ष्णं महः शमयितुं नृहरेस्तदानीं देवाज्ञयाश्च पुरतो निहितः कपीन्द्रः सिन्धूरमिश्रनवनीतविलीनतापः श्रीनारसिंह जगत कुरु सुप्रभातम्। त्वत्सम्मुखे प्रतिवसन् कपिवीरयेशः श्रीरङ्गपूजनमघं विलसत्प्रदीपैः गृह्णन् सदैव वितरत्य भयं जयं च कूटस्थकूटजगत कुरु सुप्रभातम्। तन्त्री सदा नरहरेर्मनुतन्त्रमिश्राम् कुम्भार्चनां चरति शास्त्रदेशतोऽसौ तुष्ट्यै विभोः सुजनसौख्यविवर्धनाय योगीन्द्रसिंह जगत कुरु सुप्रभातम्।